ललितोपनिषत् श्री ललिता त्रिपुर सुंदर्यै नमः। ओं परमकारण भूता शक्तिः केन नवचक्ररूपो देहः। नवचक्रशक्तिमयं श्रीचक्रं वाराही पितृरूपा कुरुकुल्ला बलिदेवता माता। पुरुषार्था सागराः देहो नवरत्ने द्वीपः। आधारनवकमुद्राः शक्तयः त्वगादिसप्तधातुभिरनेकैः संयुक्ताः सङ्कल्पाः कल्पतरवः। तेजः कल्पकोऽध्यानं रसनया भासमाना मधुराम्लतिक्तकटुककषायलवनरसा षड्रसाः। क्रियाशक्तिः पीठं कुण्डलिनी ज्ञानशक्तिरहमिच्छाशक्तिः। महात्रिपुरसुन्दरी ज्ञाता होता ज्ञानमध्यं ज्ञेयं हविः ज्ञातृज्ञानज्ञेयानां नमो भेदभावनं श्रीचक्रपूजनम्। नियतिसहितशृङ्गारादयो नवरसाः अनिमादयः कामक्रोधलोभमोहमदमात्सर्यपुण्य पापमया ब्राह्म्यादयोष्टशक्तयः। आधारनवकमुद्राशक्तयः पृथ्वप्तेजो वायव्याकाशश्रोत्रत्वक्चक्षुर्जिह्वा प्राणवाक्पाणिपादपायूपस्तमनोका विकाराः षोडशशक्तयः। वचनादानगमनविसर्गानन्दादानोपादानोपेक्षा बुद्धयो नङ्गकुसुमादिशक्तयोष्टौ। अलम्बुशाकुः विश्वोदरी वरुणा हस्तिजिह्वायस्विनी गान्धारी पूषा सरस्वतीडा पिङ्गला सुषुम्ना चेचि चतुर्दशनाडयः। सर्वसंक्षोभिन्यादिचतुर्दशारदेवताः। प्राणापानव्यानोदानसमाननागकूर्मकृकलदेवदत्तधनदशवायवः। सर्वसिद्धिप्रदादिबहिर्दशारदेवताः। एतद्वायुदशकसंसर्गोपाधिभेदेन रेचकपूरकपोषकदाहकाल्पावकामृतमिति प्राणसङ्ख्यत्वेन पञ्चविधोऽस्ति। झठराग्निर्मनुष्याणां मोहको भक्ष्यभोज्यलेह्यचोष्यात्मकं चतुर्विधमन्नं पाचयति। तदाकाशवान् सकला सर्वज्ञत्वाद्यन्तर्दशारदेवताः। शीतोष्णसुखदुःखेच्छा सत्वरजस्तमो गुणादया वसिन्यादिशक्तयोष्टौ। शब्दस्पर्शरूपरसगन्धाः पञ्चतन्मात्राः पञ्चपुष्पबाणा मन इक्षुधनुर्बल्यो बाणो रागः पाशोद्वेषोऽङ्कुशः। अव्यक्तमहत्तत्त्वाहङ्कारकामेश्वरी वज्रेश्वरी भगमालिन्योऽन्तस्त्रिकोणाग्रदेवताः। पञ्चदशतिथिरूपेण कालस्य परिणामावलोकन पञ्चदशनित्या शुद्धानुरूपादिदेवताः। निरुपाधिसार्वदेवकामेश्वरी सदानन्दपूर्णा स्वात्मैक्यरूपललिता कामेश्वरी सदानन्दघनपूर्णा स्वात्मैक्यरूपा देवता ललितामिति। साहित्यकरणं सत्वं कर्तव्यमकर्तव्यमिति भावना मुक्ता उपचाराः। अहं त्वमस्ति नास्ति कर्तव्या कर्तव्यमुपासितव्यानुपासितव्यमिति विकल्पना मनोविलापनं होमः। बाह्याभ्यन्तरकरणानां रूपग्रहणयोग्यतास्तीत्यावाहनं। तस्य बाह्याभ्यन्तरकरणानामेकरूपविषयग्रहणमानसं रक्तशुक्लपदैकीकरणं पाठ्यम्। उज्ज्वलदामोदानन्दात्सानन्दनमर्घ्यं स्वच्छास्वतः शक्तिरित्याचमनं। चिच्छन्द्रमयी स्मरणं स्नानं
चिदग्निस्वरूप परमानन्दशक्तिस्मरणं वस्त्रं प्रत्येकं 27 भिन्नत्वेन इच्छाक्रियात्मक ब्रह्मग्रन्थिमयी सतं तु ब्रह्मनाडी ब्रह्मसूत्रं सव्यातिरिक्तवस्त्रं सङ्गरहितं स्मरणं विभूषणं स्वच्छन्दपरिपूर्णस्मरणं गन्धः समस्तविषयाणां मनस्थैर्येणानुसन्धानं कुसुमं तेषामेव सर्वदा स्वीकरणं धूपः पवनाच्छिन्नोर्ध्वज्ज्वाला सच्चिदाह्लादाकाशदेहो दीपः समस्तयातायातवर्जनं नैवेद्यम् अवस्थात्रयैकीकरणं ताम्बूलं मूलाधारादा ब्रह्मरन्ध्रपर्यन्तं ब्रह्मरन्ध्रादा मूलाधारपर्यन्तं गतागतरूपेण प्रादक्षिण्यं तुरीयावस्थानं संस्कारदेहशून्यं प्रमादितावर्ति मज्जनं बलिहरणं सत्त्वमस्ति कर्तव्यमकर्तव्यमौदासीन्यमात्मविलापनं होमः भावनाविषयानामभेदभावनातर्पणं स्वयं तत्पादुकानिमज्जनं परिपूर्णध्यानम् एवं मूर्तित्रयं भावनया युक्तो मुक्तो भवति तस्य देवतात्मैक्यसिद्धिस्थितिकार्याण्यप्रयत्नेन सिद्ध्यन्ति स एव शिवयोगीति कथ्यते इति श्रीललितोपनिषत् सम्पूर्णा।